ज्ञानादं कृत्वा अपसर्पन्ते भूता ये भूता भूमि संस्थिताः ये भूता विघ्नकर्तारते गच्छन्तु शिवाज्ञया अपक्रामन्तु भूताद्याः सर्वे ते भूमिवारकाः सर्वेषामविरोधेन पूजा कर्म समारभेत् पृथ्वीत्वया धृता लोका देवी त्वं विष्णुना धृता त्वं च धारयमान् देवी पवित्रं कुरु चासनम् भूमिं प्रार्थ्या शुभदितौ शोभने मुहूर्ते आद्य ब्रह्मणः द्वितीय परार्धे श्रीहरेः श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे दण्डकारण्ये गोदावर्याः दक्षिणे तीरे शालीवाहनशके बौद्धावतारे रामक्षेत्रे अस्मिन् वर्तमाने व्यावहारिके चान्द्रमानेन प्रभवादि षष्ट्याः संवत्सराणां मध्ये श्रीमद् क्रोधिनाम संवत्सरे दक्षिणायणे वर्षऋतौ श्रावणमासे शुक्लपक्षे सप्तम्यां शुभतिथौ वासरः सर्वसिद्धिवासरयुक्तायां शुभवार शुभनक्षत्र शुभयोग शुभकर्णाद्येवं गुणविशेषणविशिष्टायामस्यां शुभतिथौ मम उपात तथा च स्वस्ति पुण्याः वाचनाख्यं कर्मणः पुण्याः वाचनाख्यं कर्म करिष्ये इति संकल्प्य ओम कलशं प्रार्थ्य कलशं गन्धाक्षतपत्रपुष्पैरभ्यर्च्य हस्तेनाच्छाद्य रुद्रसमाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगुणा स्मृताः कुक्षौतसागराः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदो यजुर्वेदः सामवेदो हितर्वणः अङ्गैः सहिताः सर्वे कलशामृतसमाश्रिताः आर्यान्तु देवपूजार्थं दुरितक्षयकारकाः गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदा सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु कलशे गङ्गा सर्वतीर्थान्यावाहयामि तेनोदकेन पूजोपकरणानि पूजाद्रव्याणि सम्प्रोक्ष्य देवमात्मानं प्रोक्ष्यसे जलपुष्पं च विसृज्य आदौ निर्विघ्नता सिद्ध्यर्थम् उत्तरोत्तराभिवृद्ध्यर्थं महागणपति प्रार्थनाख्यं पूजाख्यं कर्म करिष्ये गणपति सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्यास्योत्तं नमामि गजाननं सुमुखश्चैकदन्तश्चाकपिलो गजकर्णकः लम्बोदरश्च